शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। विष्णवे यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। विष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमत्यन्त प्राप्नुयुर्मान वा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात् श्रीभीष्म उवाच जगत् प्रभुम् देवदेव अनन्तम् पुरुषोत्तमम् स्तुवन् नाम सहस्रेण पुरुषोत्थितः नित्यम् भक्त्या पुरुषमव्यवन् नमस्यमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् सर्व भवेत् ब्रह्मण्यम् सर्वधर्मज्ञं लो लोकनाथम् महद्भूतम् सर्वभूत भवद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरी काक्षंस्तवै सदा परमं यो महत् तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणाम् पवित्रं यो मङ्गलानाम् च मङ्गलम् दैवतम् च भूतानाम् यो यिला यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रणयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य प्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु यानि नामानि गौण्णानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेद व्यासो महामुनिः तथा देवो भगवान् देवकी सुतः अमृतांशुद्भवो बीजम् शक्तिर्देवकीनन्दनः की, शक्तिर की तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभु महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्री, महा श्री वेद व्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्भवो भानुरिति बीजम् देवकीनन्दन श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्ख की चक्रीति कीलकम् शार्ङ्गधन्वा धन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामथः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकार इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे प्रीत् सहस्रनाम जपे विनियोगः ध्यानम् क्षीयो प्रदेशे शुचि मणि विलसत् सैकते मौक्तिका माला स्फटिक मणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्त पीयूष वर्षैः आनन्दीन पुणीयादरे गदा शङ्ख पाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वीरसुर नीलश्चन्द्रूव्यौ च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वम् सुरनरखग भोगि गन्धर्व दैत्यैः चित्रम् रं रम्यते तम् त्रिभुवन वपुषम् विष्णुमीशम् नमामि ॐ नमो भगवते वासुदेवाय शान्तारं भुजन पद्मनाभं सुरेशं। विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगि धृध्यानगम्यम् वन्दे विष्णुं भवभयहरं भयहरं सर्वलोकैकनाथम् मेघश्यामम् पीत कंशेय वासं श्रीवत्साङ्कम् कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय दाक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ शङ्ख चक्रम् सकिरीट कुण्डलम् सपीत वस्त्रम् सरसि रुपेक्षणम् सहार वक्षस्थलशोभि कौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुम् श्रीवत् वक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमश विश्वम् विष्णुर्मषत्कारो भूतभव्य प्रभुः भूतहृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधान पुरुषेश्वरः नारसिंहव पुश्रीमान् केशवः पुरुषोत्तमः सर्वः शर्व शिवस्थानुर्भूता सम्भवो भव नो प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्भुरादित्य पुष्कराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषि केश विश्वकर्मा मनुस्पष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतश्रित पवित्रम् मङ्गलम् परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन् विधावी विक्रम क्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशरणं शर्म विश्वरेत प्रजा भवः अधः संवत्सरो सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरवेयात्मा सर्वयोग विश्रुतः वसुर्वसुमनाः सत्यः समात्मा संविदः समः अमोघः पुण्डरीकाक्षो वृष कर्मा वृषाकृतिः रुद्रो बहुशिरा ब्रुर्विश्वयो निःशुचिश्रवाः अमृत शाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनोजनार्दनः वेदो वेदविद्वं यंगो वेदंगो वेदविद कवि ही लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृता कृता चतुरात्मा चतुर भ्राजिष्णुर्भोजनं भोक्ता दम्भस चतुर भुजा है ब्राज्यस्तुर भोजनं भक्ता सहिष्णुर्यजगदादिजा है आनागोविजयोजेता विश्वयोनिपुनर्वसु अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः महाशक्तिर् महाद्युतिः आत्मा महाधृध महे श्वासो मही भर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदम्पतिः मरीचिद्दमनोऽहंसत् सुपर्णो भुजगोत्तमः हिरण्यनाभः सु तपः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धि स्थिरः अजो दुर्मर्शन शास्ता विश्रुदात्मा सुरारिभ गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिष सी वाचस्पतिरुदारधीः अग्रणी ब्राह्मणी श्रीवान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अधः संवर्त को सुप्रसाद प्रसन्नात्मा विश्वधृक् सत्कर्ता सत्कृतस्साधु जन्धुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृक्षुजिः सिद्धार्थ सिद्ध सङ्कल्पसिद्धि दःसिद्धि साधनः वृषा हि वृषभो विष्णुर्वृषभर्व वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपशिपि विष्टप्रकाशनः ओज तेजोद्युति धरप्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रां शुर्भास्कर द्युतिः अमृतां शुद्धो सुरेश्वरः औषधम् जगदस्य सेतुः सत्य धर्म पराक्रमः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्ट शिष्टेष्टः शिखण्डी न वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतिथ वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्द धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तार शूर शौरिर्जनेश्वरः पद्मी महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमत् समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दमोदरः सह महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोमणो देव परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परधिपरमस्पष्ट